गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां ओमश्रवस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिं हवामहे कविं कवीनां
ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम्
गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम्
ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम्
गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम्
ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम् गणानां त्वा गणपतिहुं अवर्महे कविं कवीनाम् ओमस्रस्तवं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोदिपि सीदसादनम्
गणानां त्वा गणपतिहुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिहुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिहुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः गणानां त्वा गणपतिहुं हवामहे कविं कवीनाम् उपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पते आनो शृण्वन्नोतिभिः